अस्मद्गुरुभ्यो नमः। अस्मदे परमगुरुभ्यो नमः। अस्मदे सर्वगुरुभ्यो नमः। अस्मदे आचार्यगुरुभ्यो नमः। श्रीमान् वेङ्कटनाथार्य कवितार्यकेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सुधार्थे। गुरुभ्यः तद्गुरुभ्यश्च नमो वाहं धीमहे प्रणीमहे च तत्राद्यौ दम्पति जगदां पथे। सुषयाः सूर्यैः सर्वलिप्सतैः दासमृतमात्मां नवप्रज्ञपरेष्वयं शुक्लां परधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेते सर्वविघ्नोपशान्तये। यस्य ध्वरितवक्त्राख्या पारिषद्यापकर्षतं विघ्नं निघ्नन्ति सततं विश्वक्षेणं तमाश्रये। हरिरों दक्षथे गोविंद गोविंद गोविंद। अस्य श्रीभवनः महापुरुषस्य विष्णोराख्य वर्धमानस्य आद्य ब्रह्मणः तृतीयवरार्धे श्री श्वेतवराहगल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमे भादे जम्बद्वीपे भारतवर्षे भरतखण्डे ग्रहाब्धे निरूः दक्षिणे भाष्ये अस्मिन् वर्धमाने नवहारिहे नववादे षष्ठी संवत्सराणामध्येष्टे स्वभृते नाम संवत्सरे उत्तरायणे शिशिरऋतौ कुम्भमासे कृष्णपक्षे नवम्यां शुभतिथौ वासरः इन्दुवासरयुक्तायां ज्येष्ठानक्षत्रयुक्तायां श्रीविष्णुयोग श्रीविष्णुकर्ण शुभयोग शुभहरण एवं गुण शेषेण अधिष्ठायाम् अस्यां नवम्यां शुभतिथौ श्रीभवदाख्य श्रीमन्नारायण प्रीत्यर्थं श्रीभूमिनीलासमेत लक्ष्मी हयवदन स्वामी सन्निधौ यजमानस्य गोत्रोद्भवस्य शिवस्य गोत्रोद्भवस्य चित्रानक्षत्रे तुलारासक्षमालानाम्यायाः शिवगोत्रोद्भवस्य पुरप्रोष्ठबलानक्षत्रे कुम्भरासधनिषाणाम्यायाः शिवगोत्रोद्भवस्य पुष्यनक्षत्रे कटकरासु हरीश प्रभु शंकर नामधेयस्य कौशिकगोत्रोद्भवस्य महानक्षत्रे सिंहरासु महालक्ष्मीधाम्यायाः जम्बुमहर्षिगोत्रोद्भवस्य सविक्तानक्षत्रे कुम्भरासु कपिलन्नामधेयस्य कौशिकगोत्रोद्भवस्य अनुराधानक्षत्रे उचितिंसायि नामधेयस्य शिवगोत्रोद्भवस्य स्वातिनक्षत्रे तुलारासो त्रयादर्शनिनाम्यायाः विष्णुगोत्रोद्भवस्य चित्रानक्षत्रे तुलारासो राघवर्षणिनाम्यायाः शिवगोत्रोद्भवस्य हस्तनक्षत्रे कन्यारासो पूर्वचानाम्यायाः उत्तरप्रोष्ठपरानक्षत्रे धीरशक्तिवेन्नामधेयस्य अनुराधानक्षत्रे वृश्चिकरासो दिव्यवर्षणिनाम्यायाः मार्कण्डेय महर्षिगोत्रोद्भवस्य अनुराधानक्षत्रे वृश्चिकरासो निखिलेश नामधेयस्य वादूलगोत्रोद्भवस्य अनुराधानक्षत्रे वृश्चिकरासो श्रीहरी नामधेयस्य कोटलगोत्रोद्भवस्य उत्तरप्रोष्ठपदानक्षत्रे मीनरासो धनष्ठिनाम्यायाः विष्णुगोत्रोद्भवस्य पूर्वप्रोष्ठपदानक्षत्रे मीनरासो शक्तिरोषन्नामधेयस्य शिवगोत्रोद्भवस्य आरुद्रानक्षत्रे मीनरासो आरुद्रानक्षत्रे मिथुनरासो कैलासनामधेयस्य शिवगोत्रोद्भवस्य हस्तनक्षत्रे कन्यारासंहितानाम्यायाः जनकुलगोत्रोद्भवस्य पूर्वप्रोष्ठपरानक्षत्रे कुम्भरासो दीपन्नामधेयस्य। अक्कमुडयान् गोत्रोद्भवस्य उत्तरप्रोष्ठपरानक्षरमिणदासो श्रीराज मुत्तय्या नामधेयस्य विष्णुगोत्रोद्भवस्य चित्रानक्षत्रे तुलाराशि श्री भगवत् नामधेयस्य शाण्डिल्यगोत्रोद्भवस्य रोहिणी नक्षत्रे वृषभरासो चिञ्चिनिच्छानाम्न्यायाः शिवगोत्रोद्भवस्य रेवती नक्षत्रे मणरासु शरण्यानाम्न्यायाः शिवगोत्रोद्भवस्य आरुद्रा नक्षत्रे मधुरास कदीर् नामधेयस्य रेवती नक्षत्रे शिवानि आनन्द उत्तरपोष्टपराम तरुण नामधेयस्य उत्तरप्रोष्टपरानक्ष्मणदासो धानुमाल्यराछन्नामधेयस्य हस्तनक्षत्रे कन्यारासो रामेश्वरन्नामधेयस्य रविट्टानक्षत्रे कुम्भरासो गोवर्धन्नामधेयस्य विष्णुगोत्रोद्भवस्य कृत्तिकानक्षत्रे शबरासो उदयानाम्न्यायाः कपिलगोत्रोद्भवस्य आरुद्रानक्षत्रे मधुरासो खेतारीश्वरनामधेयस्य शिवगोत्रोद्भवस्य छन्नाल्मगर्षिगोत्रोद्भवस्य अपभरणि नक्षत्रे मेषरासो लावण्यानाम्न्यायाः माण्डिल्यगोत्रोद्भवस्य पूर्वबलिसिंहरासो मोघणीश्वरीनाम्न्यायाः विष्णुगोत्रोद्भवस्य उत्तरानक्षत्रे तुलारासो रक्षणादेवीनाम्न्यायाः साहनक्षत्रे तुलारासो श्रीराम नामधेयस्य शिवगोत्रोद्भवस्य उत्तराषाढानक्षत्रे मारदा जयसूर्या नामधेयस्य रोहिणी नक्षत्रे शपरास विशाल नामधेयस्य स्वादिनक्षत्रे तुलारास तमयन्तीनाम्न्यायाः अनारानक्षत्रे यतीश्वरन् नामधेयस्य मूलाधनुरासो प्रणीत पृथु नाम्न्यायाः उत्तराषाढा धनुर्दासो दक्षेश्मित्री नामधेयस्य विष्णुगोत्रोद्भवस्य पूर्वाषाढा नक्षत्रे धनुर्रासो प्रियदर्शिनी नाम्न्यायाः आश्लेषा नक्षत्रे कनकरासो ऐश्वरी लक्ष्मी नाम्न्यायाः खनिबालगोत्रोद्भवस्य पुनर्वसु नक्षत्रे कनकरासो अश्वदा नाम्न्यायाः हरिदसगोत्रोद्भवस्य आश्लेषा नक्षत्रे कनकरासुधी नाम्न्यायाः काश्यपगोत्रोद्भवस्य अभरणि नक्षत्रे मेषरासु लोकप्रीथा नाम्न्यायाः पुनर्वसु नक्षत्रे मधुरासो हरिणी नाम्न्यायाः कविट्टा नक्षत्रे महाररासो कृतिहा नाम्न्यायाः विष्णुगोत्रोद्भवस्य पूर्वबलगुणि सिंहरासो राघवराम नामधेयस्य पादूलगोत्रोद्भवस्य साहा नक्षत्रे वृश्चिकरासो शेषगोपाल श्रीनिवास राघव शर्मणः सङ्गमहर्षि गोत्रोद्भवस्य चित्रानक्षत्रे कन्यारा सङ्गसूर्य विघ्नेश नामधेयस्य स्वर्णगिरि गोत्रोद्भवस्य स्वादिनक्षत्रे तुला सन्तोष काव्यानाम्न्यायाः विष्णुगोत्रोद्भवस्य आभरणि नक्षत्रे मेषः लोकेन्द्रा नामधेयस्य शिवगोत्रोद्भवस्य पूर्वबलुमणि सिंहरासि मिथुन् नामधेयस्य भारद्वाजगोत्रोद्भवस्य जन्मरास अश्विनी नाम्न्यायाः शिवगोत्रोद्भवस्य मृगशीर्षा नक्षत्रे शपरासो साई किशान्त राज नामधेयस्य जम्बमहर्षि गोत्रोद्भवस्य पुष्यनक्षत्रे कटकरास कौशिकी नामधेयस्य शिवगोत्रोद्भवस्य पुनर्वसु नक्षत्रे मधुरास हरिप्रसाद नामधेयस्य शिवगोत्रोद्भवस्य आरुद्रा नक्षत्रे मधुरासो सर्वेश विक्रम नामधेयस्य श्रीगरि गोत्रोद्भवस्य अदविषा नक्षत्रे कुम्भरासो श्रेयानाम्न्यायाः समराय गोत्रोद्भवस्य अष्टनक्षत्रे कन्यारास नवीन नामधेयस्य रोहिणी नक्षत्रे रवरास विशाल नामधेयस्य विष्णुगोत्रोद्भवस्य पूर्वप्रोष्ठपरा नक्षत्रे कुम्भरा सोनिया नाम्न्यायाः नन्दगोपालगोत्रोद्भवस्य अनुराधा नक्षत्रे वृश्चिकरासो नमष्टि नाम्न्यायाः शिवगोत्रोद्भवस्य पूर्वबल्गुणि नक्षत्रे सिंहरासो मिथुन् नामधेयस्य अनुराधा नक्षत्रे वृश्चिकरासो अक्षया नाम्न्यायाः भार्गवगोत्रोद्भवस्य उत्तराषाढा नक्षत्रे मानास ऐश्वर्या नाम्न्यायाः मेघवर्गगोत्रोद्भवस्य मृगशीर्षा नक्षत्रे मधुरासो काव्यानाम्न्यायाः शिवगोत्रोद्भवस्य आरुद्रा नक्षत्रे मधुरासो षष्ठिकानाम्न्यायाः पूर्वबल्वणि सिंहरासो लक्षयानाम्न्यायाः पुष्यनक्षत्रे कटकरसेमच्छन्द्रन्नामधेयस्य मूलाधनुराजन्नामधेयस्य। अनुराधा नक्षत्रे उचि शिवनेत्रा नामधेयस्य शिवनेत्रा नाम्न्यायाः शिवगोत्रोद्भवस्य पूर्वाषाढ धनुरास अरविन्द नामधेयस्य पूर्वप्रोष्ठपरा नक्षत्रे कुम्भरा त्रिविक्रम नामधेयस्य हरिदस गोत्रोद्भवस्य उत्तरप्रोष्ठपरा नक्षत्रे मणदासौ श्रीकान्त नामधेयस्य समानक्षत्रे महाराज जशवन्त नामधेयस्य गोत्रोद्भवस्य पूर्वाषाढ धनुरास अभिनया नाम्न्यायाः अनुराधा नक्षत्रे उच्चिरास अक्षरा नाम्न्यायाः दशिक गोत्रोद्भवस्य पूर्वाषाढ धनुरासो आदिश नामधेयस्य शिवगोत्रोद्भवस्य त्रिभिट्टा नक्षत्रे कुम्भरासो गणेश्वर नामधेयस्य कोत्तञ्चि महर्षि गोत्रोद्भवस्य आरुद्रा नक्षत्रे मुथरासो गणेश कुमरन् नामधेयस्य विष्णुगोत्रोद्भवस्य चित्रा नक्षत्रे कन्यारासो राहुलकृष्णा नामधेयस्य यटिबालगोत्रोद्भवस्य साहा नक्षत्रे तुलारासो देवशाङ्कृति नामधेयस्य नन्दगोपालगोत्रोद्भवस्य चित्रा नक्षत्रे कन्यारास रामच्छन्दिरन् नामधेयस्य शिवगोत्रोद्भवस्य महानक्षत्रे सिंहरासि मित्रा नाम्न्यायाः पूर्वबलुगुणि सिंहरासो मोनिषा नाम्न्यायाः श्रवणनक्षत्रे मारास गौतम नामधेयस्य आश्लेषा नक्षत्रे तरुण चन्दन नामधेयस्य ज्येष्ठा नक्षत्रे उच्चिरत्यष्टि नाम्न्यायाः आभरण नक्षत्रे मेषरासो लोकेश मय्यप्पन् नामधेयस्य अन्धगोपालगोत्रोद्भवस्य चित्रागण्य नामधेयस्य विष्णुगोत्रोद्भवस्य ज्येष्ठा नक्षत्रे नवीन कृष्णन् नामधेयस्य विष्णुगोत्रोद्भवस्य साहा नक्षत्रे तुलारासो दक्षिण ज्योतिनाथन् नामधेयस्य विश्वामित्रगोत्रोद्भवस्य कृतिका नक्षत्रे ऋषभरास अभिषेक नामधेयस्य सनातन महर्षि गोत्रोद्भवस्य महानक्षत्रे सिंहरास मुरलीधरन् नामधेयस्य उत्तराषाढ नक्षत्रे महारासो जयष्टि नाम्न्यायाः नैत्रप काश्यप गोत्रोद्भवस्य पूर्वाषाढ धनुरासो दर्शिनी नाम्न्यायाः पुलिमहर्षि गोत्रोद्भवस्य अदविषा कुम्भरासो सूर्यवरदन् नामधेयस्य विष्णुगोत्रोद्भवस्य साहा नक्षत्रे तुलारासो हरीश नामधेयस्य शिवगोत्रोद्भवस्य मृगशीर्षा नक्षत्रे मधुरासो काव्या नाम्न्यायाः कालमेघमहर्षि गोत्रोद्भवस्य साहा नक्षत्रे तुलारासो देवानन्द नामधेयस्य विष्णुगोत्रोद्भवस्य रेवती मणरासो शिवष्टि नाम्न्यायाः शिवगोत्रोद्भवस्य अनुराधा नक्षत्रे वृश्चिकरासो अद्वैता नाम्न्यायाः शम्भुमहर्षि गोत्रोद्भवस्य अश्विनी नक्षत्रे मेष अभिनया नाम्न्यायाः पय्यञ्च महर्षि गोत्रोद्भवस्य अष्टनक्षत्रे कन्यारासो आनन्द नामधेयस्य शिवगोत्रोद्भवस्य महानक्षत्रे सिंहरासो अनुजा नाम्न्यायाः ध्रुवमहर्षि गोत्रोद्भवस्य समानक्षत्रे महाराजैष नामधेयस्य काश्यपगोत्रोद्भवस्य अनुराधा अक्षुशर्मणः सूर्यकुलगोत्रोद्भवस्य चित्रानक्षत्रे कन्यारासो हरिशङ्कर प्रजेश नामधेयस्य कालमेघमहर्षि गोत्रोद्भवस्य प्रविट्ठा नक्षत्रे कुम्भरासो उत्तरानाम्न्यायाः महानक्षत्रे सिंहरासि मिथुन नामधेयस्य आश्रय गोत्रोद्भवस्य पुष्यनक्षत्रे कनकरासो श्रेया महालक्ष्मी नाम्न्यायाः श्रीगरि गोत्रोद्भवस्य अवपरन् नक्षत्रे सायितरुन् नामधेयस्य शिवगोत्रोद्भवस्य रेवती नक्षत्रे मणिरासु सन्ध्या नाम्न्यायाः मानमुडियान् गोत्रोद्भवस्य अदभिषा नक्षत्रे कुम्भरासो कार्तिक कैलाश नामधेयस्य शिवगोत्रोद्भवस्य उत्तरबल्गुणि नक्षत्रे कन्यारासो प्रगदीश्वरन् नामधेयस्य पूर्वबल्गुणि सिंहरासो अनिरुद्धा नामधेयस्य उत्तरप्रोट्टपरा नक्षत्रे मणरासो बृहशक्तिवेल नामधेयस्य अनुराधा नक्षत्रे दिव्यवर्षिणि नाम्न्यायाः अनुराधा नक्षत्रे अक्षया नाम्न्यायाः कुतुकुलगोत्रोद्भवस्य जन्मलक्ष जन्मरासो प्रणव नामधेयस्य जम्बुमहर्षि गोत्रोद्भवस्य अनुराधा नक्षत्रे शान्त नामधेयस्य श्रवण नक्षत्रे महाराज श्रीवंश नामधेयस्य। अट्लमगर्षिगोत्रोद्भवस्य उत्तरबल्गुणिनक्षत्रे सिंहरासप्रीतिनाम्न्यायाः कौशीयगोत्रोद्भवस्य अनुराधानितिन्सायि नामधेयस्य विष्णुगोत्रोद्भवस्य स्वातिनक्षत्रे तुलारासरोहितानाम्न्यायाः जम्बमहर्षिगोत्रोद्भवस्य पुनर्वसुनक्षत्रे कनकरासो कृषालक्ष्मीनाम्न्यायाः शिवगोत्रोद्भवस्य पूर्वप्रोष्ठपरानक्षत्रे कुम्भरासो अश्वनीनाम्न्यायाः विष्णुगोत्रोद्भवस्य उत्तरबल्गुणिनक्षत्रे कन्यारासो प्रार्थनानाम्न्यायाः विष्णुगोत्रोद्भवस्य अपभरण्यक्षत्रे लिङ्गेश्वरनामधेयस्य शिवगोत्रोद्भवस्य पूर्वप्रोष्ठपरानक्षत्रे कुम्भरासो तरुणसायि नामधेयस्य हरितगोत्रोद्भवस्य पूर्वसिंहरासो अपूर्वा नाम्न्यायाः वस्त्रकुलगोत्रोद्भवस्य रेवती नक्षत्रे वनरासो श्रीवर्धनी नाम्न्यायाः पाकमुडयान् गोत्रोद्भवस्य उत्तरप्रोष्ठपरानरासो श्रीराजमुत्तय्या नामधेयस्य शिवगोत्रोद्भवस्य यज्ञानक्षरासो सुबिन् सन्तोष नामधेयस्य काश्यपगोत्रोद्भवस्य अनुराधानक्षरासो अक्षशर्मणः वीरबालगोत्रोद्भवस्य अवभरणिनक्षत्रे मेषरासो लक्ष्मणवीरा नामधेयस्य शिवगोत्रोद्भवस्य महानक्षत्रे सिंहरासो आयुक्षुडनामधेयस्य भरद्वाजगोत्रोद्भवस्य उत्तराषाढानक्षत्रे महरासो परमेश्वरन् नामधेयस्य क्षेमधैर्य वीर्य विषय आयुः आरोग्य धनधान्य ऐश्वर्यादि अभिवृद्ध्यर्थं सर्व विद्या पारंगतत्वसिद्ध्यर्थं सर्वासु पाठासु सुलभेन समीशेन ज्ञानप्राप्त्यर्थं सर्वासु पाठासु शतमान अङ्गप्राप्त्यर्थम् आयुः आरोग्य दृढस्थितासिद्ध्यर्थं सर्व रोगनिवारणार्थं समस्त सन्मङ्गलावाध्यर्थं सर्व ग्रहदोष निवृत्त्यर्थं सर्व जातक दोष निवृत्त्यर्थम् आदित्यादीनां नवानां गृहाणाम् आनुकूल्यं च सिद्ध्यर्थं मनसः क्लेश निवृत्त्यर्थं राजद्वारे सर्वानुकूल्य सिद्ध्यर्थं समस्त सन्मङ्गलावाध्यर्थं सर्वाभीष्ट भुवनीला समेत लक्ष्मी अयवदन दिव्य शरणारविद्योः नित्य भगवद् आराधनकाल माध्यान्मीयकाल भगवद् आराधनकाले लक्ष्मी हयग्रीव सहस्रनामार्चनाख्यं तदङ्गं श्रीसूक्तार्चनाख्यं तदङ्गं महालक्ष्मी अष्टोत्तर हदनामर्चनाख्यम् अद्य करिष्ये भवानेव सुनीयाम्य स्वरूपस्थिति प्रवर्ति अनेन आत्मा आराधनैक प्रयोजनाय परमपुरुषः सर्वदेशी श्रियपदे शेषभूतमिदं श्रीभूमनीलासमेत लक्ष्मी अयवदन स्वामी सन्निधौ नित्य भगवदाराधनकाल माध्यान्मीयकाल भगवदाराधनकाले लक्ष्मी अयग्रीव सहस्रनामार्चनाख्यं तदङ्गं श्रीसूक्तार्चनाख्यं तदङ्गं महालक्ष्मी अष्टोत्तर अदनामर्चनाख्यं कर्म भगवान् स्वप्नेषु प्रीतये स्वयमेव कारयति। हरि ओम हरि ओम। ओम हरि ओम। प्राप्त यदुश्रेष्ठ समाज कर्मणे हरि ओम हरि ओम। अग्नाय वीरे ज्ञानव्यदाते हरि ओम हरि ओम। सन्नो देवीरविश्रामो भवन्तु भीतये संयोरविष्णुवन्दना हरि ओम हरि ओम। ओम व्याहरेत् महिवर्षात् नारायणायेति वरिष्ठात् ओमित्येकाक्षरम् अमिवैसे अक्षरे नारायणायेति पञ्चाक्षराणि एतद्वै नारायणस्य अष्टाक्षरं पदम् वै नारायणस्य अष्टाक्षरं परमध्येते सर्वमायिरेते धदेराजस्फोर्णोभस्यम् तदामृतत्वमश्रुते दामृतत्वमश्रुतैते एवं भेदा इत्थमृतधर्माचराण्यानि कार्याणि प्रदक्षिणा। तं दृष्ट्वा रतिहन्तारं हरिहीना सुखावहं बभूविष्टा वैदेही वन्दानं पद्यस्वते परे योगे चन्द्राया वृन्दा ஞானானந்தமயம் தேவம் ஆதாரம் சர்வவித்யானாம் வாசுதேவாய நமஹ சங்கர்ஷணாய நமஹ பிரத்யும்னாய நமஹ அனிருத்தாய நமஹ கேசவாய நமஹ நாராயணாய நமஹ மாதவாய நமஹ கோவிந்தாய நமஹ விஷ்ணவே நமஹ நாராய நமஹ விக்ரமாய நமஹ வாமனாய நமஹ ஸ்ரீதராய நமஹ விஷேகேஷாய நமஹ வாமனாய நமஹ ராம ராம ராமாய நமஹ கிருஷ்ணாய நமஹ கல்கினே நமஹ ஜ்வாலா நரசிம்மாய நமஹ கோபில நரசிம்மாய நமஹ மாலோல நரசிம்மாய நமஹ குரோட நரசிம்மாய நமஹ காரஞ்ச நரசிம்மாய நமஹ பார்கவ நரசிம்மாய நமஹ யோகானந்த நரசிம்மாய நமஹ சத்ரபட நரசிம்மாய நமஹ பாவன நரசிம்மாய நமஹ பானக நரசிம்மாய நமஹ லக்ஷ்மீ நாரசிம்மாய நமஹ ஸ்ரீ உமநீலா சமேத ஹயக்ரீவாய நமஹ ஸ்ரீம் நமஹ ஹம்சாய நமஹ ஹயக்ரீவாய நமஹ ஐமோமாத்மனே நமஹ भीमात्मने नमः अश्वते नमः भगाय नमः भगवते नमः सस्यात्मने नमः स्वाहात्मने नमः भूषणात्मने नमः अलमात्मने नमः बणात्मने नमः ह्रीं नमः क्रों नमः ह्लौं नमः कल्कग्रीवाय नमः कामधाय नमः कमलादिच्युतशङ्काय नमः निषदे नमः निच्छैरात्मने नमः सममात्मने नमः ओम तत्त्वं नमः ओम विघमं नमः अग्नाय नमः तनेनात्मने नमः ओम जगत्मे नमः बहवे नमः ध्रुवाय नमः भूतभृते नमः भूरिदाय नमः आग्ने नमः पुण्डरीकाक्षाय नमः परमेष्ठिने नमः प्रभावणाय नमः भवे नमः वर्गाय नमः बन्धवे नमः भयध्वंसिने नमः वामनाय नमः ध्यते नमः उदयाय नमः ओम नमः उरुगायाय नमः ब्रह्माय नमः धाराय नमः देवाय नमः ओम दानाय नमः निदानाय नमः ओम निलयाय नमः हरये नमः हिरण्यगर्भाय नमः हेमाङ्काय नमः हिरण्यस्रवे नमः ओम ईशित्रे नमः ओम हिरण्यकेताय नमः ओम हिमग्ने नमः ओम हेमवासवे नमः ओम देशिनाय नमः ओम आदित्यमण्डलान् दत्ताय नमः ओम मोदमानाय नमः ओम सम्मोहनाय नमः ओम गोपते नमः अन्नस्य रसे नमः मात्रे नमः चन्द्रायै नमः सूर्यायै नमः प्रकृत्यै नमः विहृत्यै नमः श्रीविद्यायै नमः सर्वभूत हितप्रदायै नमः श्रद्धायै नमः विभूत्यै नमः सुरभ्यै नमः वाचां श्रुतायै नमः सुखायै नमः धन्यायै नमः शिरोधार्तवसम्भवायै नमः अनुग्रहपदायै नमः बुद्धये नमः। अनघायै नमः हरिवल्लभायै नमः अशोकायै नमः अमृतायै नमः दीप्तायै नमः लोकशोकनाशिन्यै नमः धर्मनिलयायै नमः करुणायै नमः लोकमात्रे नमः पद्मप्रियायै नमः पद्महस्तायै नमः पद्माक्षै नमः पद्मसुन्दर्यै नमः पद्मोद्भवायै नमः पद्ममयै नमः पद्मनाभप्रियायै नमः रमायै नमः देव्यै नमः पद्मिन्यै नमः भक्तहन्दिन्यै नमः पुण्यहस्तायै नमः प्रसन्नायै नमः प्रसादादमुखिप्रभायै नमः चन्द्रवदनायै नमः चन्द्रसहोदर्यै नमः चतुर्भुजायै नमः इन्दुरायै नमः इन्दुशीतलायै नमः आह्लादजनन्यै नमः पुष्पायै नमः शिवकर्यै नमः ॐ विमलायै नमः विश्वजनन्यै नमः ॐ नवदुर्गायै नमः महालक्ष्म्यै नमः ब्रह्म विष्णु रुद्रात्मिकायै नमः त्रिकालज्ञानसम्पन्नायै नमः भुवनेश्वर्यै नमः नित्यकल्याण्यै नमः नित्यवैभवधारिण्यै नमः अष्टाक्षर महामन्त्रस्वरूपवदै नमः अनेक औदार्य समङ्गल्यदायकायै नमः श्रियै नमः सकल साम्राज्य महाश्रियै नमः स्वाभीष्टसिद्धिरस्तु सर्वविद्यापारङ्गतत्त्वसिद्धिरस्तु भक्ताभीष्टवरप्रद सिद्धिरस्तु प्रजाभ्य परिपालयन्ताम् अयेन मार्गेण महीमहीषाम् को ब्राह्मणेभ्य सुखमस्तु नित्यम् लोका समस्ता सुखिनो भवन्तु। काले वर्षति पर्जन्य दिवि यस्य सागिने देशोऽयं क्षोभरहितो ब्राह्मणा सन्तु निर्भयम्। उपचारावदेशेन कृतानर्हन्मया अपचाराणि मां सर्वान् क्षमस्व पुरुषोत्तमम्। Amen. பரிமுகமாய் அருளியம் பரமன்காண்மன் சென்னமணி கதிர் கவரி வீச தங்கம் அவை முருள தங்கமலமேறி அண்ணாமலை படையோடம் அமரர் செல்வத்து அடியெழுந்தோர் நின்று வந்த அமரர் கோவே வந்து பண்ணுகளை பொருளை எல்லாம் श्रीमद्वेदमहाश्रावणाचार्य सर्वतन्त्र स्वतन्त्रो मे वेदान्ताचार्य श्रीभगवद्रामानुज सिद्धान्त निर्धारण सार्वभौम रङ्गणाधिपति पादुकादेव महादेव அருளாப்பாடு ஆதிவன் கடகோபேதேந்திர மகாதேசிகன் அருளாப்பாடு ஸ்ரீ சட்டபராங்குதேந்திர மகாதேசிகன் அருளாப்பாடு ஸ்ரீ ஸ்ரீனிவாசேந்திர மகாதேசிகன் அருளப்பாடு ஸ்ரீ சங்கநாதேந்திர மகாதேசன் அருளப்பாடு ஸ்ரீ வேதாந்த தேசிகேந்திர மகாதேசன் திருமருளம் தெல்லறிவும் அருமையிலாமை புறவாமலாம் திருமருளம் தெல்லறிவும் அருமையிலாமை புறவம் எல்லாடியவர்களுக்கும் ஆறுபயன் பயனுமே எல்லாடியவர்களுக்கும் ஆறுபயன் பயனுமே श्रीमन्न सुधाय वेदान्तदेशिकं தமிழ்மறைகள் தெளிந்துரைப்போன் தந்தருள்வான் அகிலாவகல பெருமாள் ஜகதோனியை பேசிய நாராயண உள்ள வருமா? அண்ணா வந்தாங்க பெருசா அண்ணா வந்தா சூப்பர்ண்ணா. Lakshmikanthan Kannana அப்படியே.